सुप्रभातम। नमो नमः। भवतां सर्वेषां स्वागतं करोमि। चिन्तयामि भवन्तः सर्वे कुशलिनः स्युः। अद्य वयं शिक्षायाः पारम्परिकम् उद्देश्यं ट्रेडिशनल एम ऑफ एजुकेशन इति विषयम् आश्रित्य पठिष्यामः। भवन्तः जानन्ति शिक्षायाः अनेकानि पारम्परिकाणि उद्देश्यानि वर्तन्ते, यथा ज्ञानप्राप्तिः, मोक्षप्राप्तिः, ऋणत्रयात् मुक्तिः, ईश्वरभक्तिः, धार्मिकभावनायाश्च विकासः, आध्यात्मिकभावनायाः विकासः, एवं प्रकारेण अनेकानि पारम्परिकाणि उद्देश्यानि वर्तन्ते। पारम्परिकाणि उद्देश्यानि अस्माकं भारतीय ज्ञान प्रणाल्यां, भारतीय परंपरायां, विशिष्य प्राचीनकालीन शिक्षा प्रणाल्यां, प्राचीन शिक्षा व्यवस्थायां यानि उद्देश्यानि निर्दिष्टानि आसन् तानि पारम्परिकाणि उद्देश्यानि भवन्ति। तर्हि तेषु पारम्परिकेषु उद्देश्येषु मुख्यानि बहूनि उद्देश्यानि वर्तन्ते। तेषां नामानि भवन्तः जानन्ति। अद्य क्रमशः जानीमः। आगच्छन्तु, अत्र पश्यामः। सर्वादौ ज्ञानप्राप्तिः वा ज्ञानप्राप्त्युद्देश्यम्। प्राचीन भारतीय परंपरायां, प्राचीनकालीन शिक्षा पद्धत्यां शिक्षायाः प्रमुखमुद्देश्यं किमासीत्? ज्ञानप्राप्तिः। किमर्थं ज्ञानप्राप्तिः? किमर्थं? ज्ञानस्य का विशेषता वर्तते? किमर्थं सामाजिकः केवलं ज्ञानप्राप्त्यर्थमेव पठन्ति? आगच्छन्तु, जानीमः। ज्ञानस्य महिमा अत्यन्तं विस्तृतः। भारतीय समाजे ज्ञानस्य वैशिष्ट्यानि बहूनि आसन्। तत्र सर्वादौ न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। श्रीमद्भगवद्गीतायां भगवान् श्रीकृष्णः वदति किम्? न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते। इह अस्मिन् संसारे ज्ञानमेव पवित्रं वस्तु किमपि नास्ति। ज्ञानमेव सर्वोत्कृष्टं, सर्वश्रेष्ठं, पवित्रं वस्तु अस्मिन् संसारे वर्तते। तस्मात् एव कारणात् जनाः ज्ञानप्राप्त्यर्थं गुरुकुलं प्रति, आश्रमं प्रति गच्छन्ति। ज्ञानप्राप्ति उद्देश्यमेव शिक्षायाः प्रमुखमुद्देश्यम् आसीत्। यतोहि ज्ञानं सर्वोत्कृष्टं पवित्रं वस्तु अस्ति इति। तथैव ज्ञानाग्ने सर्वकर्माणि भस्मसात् कुरुते तथा। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। गीतायां भगवान् स्वयं वदति, यदा ज्ञानाग्निः प्रज्वलितः भवति, सामाजिकानां ज्ञानं वर्धते। यदा सामाजिकः ज्ञानाभिभूतः भवन्ति, तदानीं तेषां सर्वाणि कर्माणि किं भस्मीभूतानि जायन्ते। सर्वाणि कर्माणि इत्युक्ते अत्र अनैतिककर्माणि, पापकर्माणि, दुष्कर्माणि सर्वाणि भस्मीभूतानि, दग्धीभूतानि भवन्ति। तस्मात् एव ज्ञानप्राप्तिः।
अवगतम्? अस्तु। तदनन्तरं पुनः सत्यं ज्ञानम् अनन्तं ब्रह्म प्रज्ञानं ब्रह्म। उपनिषदां वाक्यानि वर्तन्ते। ज्ञानमेव सर्वदा सत्यं भवति, अन्यत् सर्वम् असत्यम्। ज्ञानं सत्यं भवति, अनन्तं भवति, ज्ञानस्य परिसमाप्तिः कदापि न जायते। ज्ञानं ब्रह्मस्वरूपं भवति। प्रज्ञानं ब्रह्म, ज्ञानमाध्यमेन परं ब्रह्मणः परम तत्पस्य प्राप्तिः संभवति। तस्मात् ज्ञान प्राप्तिः प्राचीनकालीन शिक्षा व्यवस्थायाः शिक्षायाः उद्देश्यम् किमस्ति? ज्ञान प्राप्तिः। एवमेव ज्ञानात् ऋतेन मुक्तिः, मोक्ष प्राप्तिः, मुक्तिः शिक्षायाः उद्देश्यम् एतदपि वर्तते। तर्हि मुक्तिः कथं जायते? केन साधनेन? ज्ञानेन एव मुक्तिः संभवति। ज्ञानात् ऋतेन मुक्तिः, ज्ञानं विना मुक्तिः नास्ति। तस्मात् एव कारणात् जनाः ज्ञानं प्राप्नुवन्ति। प्राचीनकालीन शिक्षा व्यवस्थायाम् एतत् उद्देश्यं वर्तते, ज्ञान प्राप्तिः। अवगतम्? इतोपि अत्र ज्ञानं तृतीयं मनुजस्य नेत्रं समस्ततत्त्वार्थविलोकिदक्ष्यम्। ज्ञानं तृतीयं मनुजस्य नेत्रं, ज्ञानं यद् वर्तते मनुष्यस्य तृतीयं नेत्रमस्ति। वयम् अस्माकं चर्मचक्षुभ्यां केवलं पश्यामः, सांसारिक वस्तु पश्यामः। अस्माकं समक्षं यदस्ति तदेव केवलं वयं द्रष्टुं शक्नुमः। केन माध्यमेन? अत्र चर्मचक्षुभ्यां। परन्तु ज्ञानचक्षुः यदा उदेति, ज्ञानरूपकं तृतीयं नेत्रं यदा उदेति, किं जायते? मनुष्यः सर्वविधं तत्त्वं द्रष्टुं शक्नोति, परं ब्रह्मणः स्वरूपं द्रष्टुं शक्नोति। किं कर्तव्यं, किम् अकर्तव्यं, किं नैतिकं, किम् अनैतिकं, किं पापं, किं पुण्यम्, एतत् सर्वं ज्ञातुं प्रभवति। केन माध्यमेन? ज्ञानचक्षुभ्याम्। ज्ञानं तृतीयं मनुजस्य नेत्रम्। मनुष्यस्य तृतीयं नेत्रमस्ति। समस्ततत्त्वार्थविलोकिदक्ष्यम्। ज्ञानरूपकं तृतीयं नेत्रं किं करोति? सर्वमपि तत्त्वं विश्वब्रह्माण्डस्य समग्रमपि वस्तुजातं समग्रं तत्त्वं द्रष्टुं प्रभवति। तस्मात् ज्ञानप्राप्तिः। अवगतम्? अस्तु। एवमेव ज्ञानप्राप्तिः इत्यस्मिन् सन्दर्भे भगवान् श्रीकृष्णः श्रीमद्भगवद्गीतायां वदति, बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। शिक्षायाः प्रमुखम् उद्देश्यं किम्? परमपदस्य प्राप्तिः, मोक्षप्राप्तिः, परमतत्त्वस्य ज्ञानम्, आत्मसाक्षात्कारः, आत्मज्ञानसम्पादनम्। केन? साधनं किम्? साधनं भवति ज्ञानम्। परन्तु एकस्मिन् जन्मनि यदि वयं ज्ञानं प्राप्नुमः तत् पर्याप्तं नास्ति। भगवान् श्रीकृष्णः वदति, बहूनां जन्मनाम् अन्ते
अनेकानि जन्मानि संप्राप्य प्रत्येकस्मिन् जन्मनि सः ज्ञानाभिभूतः भवति चेत् अन्ततो गत्वा सः मां प्राप्तुं समर्थः भवति। कस्य उक्तिः? भगवतः श्रीकृष्णस्य उक्तिः वर्तते। यः जनः मोक्ष प्राप्तुम् इच्छति, यः मोक्षकामी भवति, यः परमं पदं प्राप्तुम् अग्रे आगच्छति, सः किं कुर्यात्? ज्ञानं प्राप्नुयात्। बिना ज्ञानं परमपदस्य प्राप्तिः नास्ति। बहुनां जन्मनाम् अन्ते बहूनि जन्मानि संप्राप्य सर्वेषु जन्मसु यदा मनुष्यः ज्ञानाभिभूतः भवति, ज्ञानेन परिपूर्णः जायते, तदनन्तरमेव सः परमपदं प्राप्नोति। एतदर्थं ज्ञानप्राप्तिः। एवं प्रकारेण एतेषाम् उदाहरणानाम्, एतासां सूक्तीनाम्, एतेषाम् उपनिषद् वचसाम् आधारेण वयं निष्कर्षं प्राप्नुमः यत् पारम्परिकशिक्षाव्यवस्थायां, भारतीयज्ञानप्रणाल्यां ज्ञानप्राप्तिः एव शिक्षायाः प्रमुखम् उद्देश्यम् आसीत् इति। अवगतम्? तर्हि भवन्तः सम्यक् रीत्या पठित्वा आगच्छन्तु। पुनः अग्रिमकक्षायां शिक्षायाः अन्यत् एकं पारम्परिकम् उद्देश्यं मोक्षप्राप्तिः इति विषयम् आधारीकृत्य वयम् आलोचयामः। तावत् पर्यन्तं भवद्भ्यः सर्वेभ्यः धन्यवादः। नमो नमः।